श्रीगणेशाय नमः श्रीगणेशाय नमः प्रणम्य शिरसा शिरसादेवं प्रणम्य शिरसा शिरसादेवं गौरीपुत्रं विनायकं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये आयुः कामार्थसिद्धये प्रथमम् वक्रतुण्डञ्च प्रथमम् वक्रतुण्डञ्च एकदन्तं द्वितीयकम् एकदन्तं एक द्विलीयकम् तृतीयं कृष्णपिङ्गाक्षम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमञ्च लम्बोदरम् पञ्चमञ्च षष्ठम् विकटमेव च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्रम् सप्तमम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टमम् धूम्रवर्णम् तथाष्टमम् नवमम् बालचन्द्रञ्च नवमम् बालचन्द्रञ्च दशमन्तु विनायकम् दशमन्तु विनायकम् एकादशं गणपतिम् एकादशम् गणपतिम् द्वादशन्तु गजाननम् तु गजाननं द्वादशैतानि द्वा नामानि द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः त्रिसन्ध्यम् यः पठेन्नरः न च विघ्नभयम् तस्य न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभोः सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्याम् विद्यार्थी लभते विद्यां धनार्थी लभते धनम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् मोक्षार्थी लभते गतिम् जपेद्गणपतिस्तोत्रम् जपेद जपेद्गणपतिस्तोत्रम् षड्भिर्मासैः फलम् लभेत् षड्भिर्मासैः फलम् लभेत संवत्सरेण सिद्धिञ्च संवत्सरेण सिद्धिञ्च लभते नात्र संशयः लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वायः समर्पयेत् लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः इति श्रीनारदपुराणे इति श्रीनारदपुराणे सङ्कष्टनाशनम् नाम सङ्कष्टनाशनं नाम श्रीगणपतिस्तोत्रम् सम्पूर्णम् श्रीगणपतिस्तोत्रम् सम्पूर्णम्